यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं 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 यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं
वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। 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 वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं।
वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं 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 वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं
वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृच्छेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं
वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृत्शेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं